विष्णुदेवाष्टकम्। श्रिया जुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। गुणातीतो गीतो दहन इव दीप्तो रिपुवने निरीहो निष्कायः परमगुणपूगैः परिवृतः सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रिया जुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। गुणातीतो गीतो दहन इव दीप्तो रिपुवने निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मे स जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्। ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवा विरहितो। न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः। सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं। पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्। तमीशं सद्रूपं परमपुरुषं नौमि सततम्। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाया तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मे स जगतां ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाया तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततं। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मे स जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवा विरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततं। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मे स जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाया तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततं। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो। न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलम्। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततं। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो। न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलम्। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततं। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मे स जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो। न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोत्तुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। श्रियाजुष्टं तुष्टं श्रुतिशतनुतं श्रीमधुरिपुं पुराणं प्रत्यञ्चं परमसहितं शेषशयने। शयानं यं ध्यात्वा जहति मुनयः सर्वविषयास्तमीशं सद्रूपं परमपुरुषं नौमि सततं। गुणातीतो गीतो दहन इव दीप्तो रिपुवने। निरीहो निष्कायः परमगुणपूगैः परिवृतः। सदा सेव्यो वन्द्यो मरसमुदयैर्यो मुनिगणैस्तमीशं सद्रूपं परमपुरुषं नौमि सततम्। विभो त्वं संसारस्थितसकलजन्तूनवसि यत् त्रयाणां रक्षायै ननु वरद पद्मेश जगतां। ददौ चक्रं तस्मात् परमदयया ते पशुपतिस्ततः शास्त्रं विश्वंभर इति पदेन प्रगिरति। सदा विष्णो दीने सकलबलहीने यदुपते। हताशे सर्वात्मन्मयि कुरु कृपां त्वं मुररिपो। यतोऽहं संसारे तव चरणसेवाविरहितो। न मे सौख्यं चेत् स्याद्भवति वितथं श्रेषसकलं। यदित्थं त्वं ब्रूया भजन निपुणान्यामि सततं। प्रभो भक्ता भक्त्या सकलसुखभाजो न कृपया। वद प्रोतुङ्गाय तव खलु कृपा कुत्र घटते। कथं वा भो स्वामिन् पतितमनुजोद्धारक इति। मया शास्त्रे दृष्टं गुरुजनमुखाद्वा श्रुतमिदं। कृपा विष्णोर्वन्द्या पतितमनुजोद्धारनिपुणा। अतस्त्वां सम्प्राप्तः शरणदशरण्यं करुणया। श्रियाहीनं दीनं मधुमथन मां पालय विभो। न चेल्लक्ष्मी जाने सकलहितकृच्छास्त्रनिचयो। मृषारूपं धत्ते भवति भवतो हानिरतुला। तवास्तित्वं शास्त्रं नहि भवति शास्त्रं यदि मृषा। विचारोऽयं चेत्ते मम भवपते श्रीधर हरे। न ते स्वामिन् विष्णो कुरु मयि कृपां कैटभरिपो। स्वकीयं वास्तित्वं जहि जगति कारुण्यजलधे। द्वयोर्मध्ये एकं भवति करणीयं तव विभो। कथाः सर्वाः सर्वाश्रय तव पुरस्कृत्य विरतः। विष्णुदेवाष्टकं स्तोत्रं यः पठेद्भक्तितो नरः सर्वान् कामानवाप्नोति लक्ष्मीजानेः प्रसादतः। इति जगद्गुरु शंकराचार्य स्वामी श्री शांतानंद सरस्वती शिष्य स्वामी श्री मदनंतानंद सरस्वती विरचितं विष्णुदेवाष्टकं समाप्तम। प्रिय दर्शकों, भगवान विष्णु जी की यह स्तुति सभी प्रकार के संकटों को दूर करने वाली है, सुख शांति सौभाग्य और अचल लक्ष्मी को देने वाली है। आप इसका पाठ करें, आपके घर में सुख शांति और व्यापार की वृद्धि होने वाली है। यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राम।